गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः प्रणो देवी सरस्वती वायुर्वाजिनीवती धेनामभित्रयवतु गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः। हरि ओम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्ति। ॐ नीलां देवीं शरणमहं प्रपद्ये गुणाये घृतवते सवितराधिपत्ये पयस्वते रन्धिरासानोऽस्तु ध्रुवादिशां विष्णुपत्न्यघोरास्येशाना सहसोऽया मनोता बृहस्पतिर्मातरिष्वोत वायुस्सन्धु वारावाता हविनो गृह्णन्तु विष्टम्भो दिवो धरुणपृथिव्या अस्येशाना जगतो विष्णुपत्नी। ॐ शान्ति शान्ति शान्ति। ॐ भद्रं कर्णे विशृणुयाम देवा भद्रं पश्येमाक्षभिर्यजत्राः स्तुष्टुवागुंसस्तनवे व्यसेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। ॐ तच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं सन्नो।